పవిత్రం పవిత్రం పాపనాశనం దేవకార సముద్భవం అస్మాదస్మాత్ శివం మే స్యాత్ అతశాంతిం ప్రయచ్చ మే. చెప్పండి. శ్రియ కాంతాజ కళ్యాణ నిధజే నిధజేర్థినాం శ్రీవేంకట నివాసాజ శ్రీనివాసాజ తే నమః. అస్యాం శుభతిథో అస్య దేవదేవస్య భగవతో నారాజనస్య శ్రియఃపతేః పురుషోత్తమస్య శ్రీమతు అఖిలాండ కోటి బ్రహ్మాండ నాయకస్య శ్రీభూనీల సమేతస్య శ్రీ కళ్యాణ వెంకటేశ్వర స్వామినః ప్రీత్యర్థం త్రిదినాద్వర ప్రయుక్త వసంతోత్సవం కర్మ కరిష్యమానః. తృతీయ దినే మాధ్యాహ్నకాలే స్వామినః ప్రీత్యర్థం విశేష స్నపనం కరిష్యమానః. అస్య యజమానస్య పడుబాలగోత్రోద్భవస్య వెంకట సుబ్బారెడ్డి నామదేశ ధర్మపత్ని సమేతస్య సహ యజమానస్య గోత్రోద్భవస్య శివగోత్రోద్భవస్య వెంకటస్వామి నామదేశ ధర్మపత్ని సమేతస్య అమ్ములు నామ్యాః సహ కుటుంబానాం క్షేమ సహ మమ అనుకోండి సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ పురుషార్థ ఫల సిద్ధ్యర్థం స్వామినః తృప్త్యర్థం శాంత్యర్థం అభ్యుదయార్థం చ విశేషతః వసంతోత్సవం ఆచార్య ముఖేన అహం కారయిష్యే. సర్వం శ్రీ శ్రీనివాసార్పణమస్తు. పవిత్రం కూడా విసర్జన చేయండి. అక్షతలు యజమానస్య ఆయుష్యాభివృద్ధిరస్తు. మేడం గారు ఇష్టన్నా మేడం అక్షతలు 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 అమ్మా చెప్పండమ్మా చెప్పండమ్మా. కళ్యాణాద్భుత గాత్రాజ కామితార్థ ప్రదాయినే శ్రీమతు వెంకట నాథాజ శ్రీనివాసాజ తే నమః. అస్యాం శుభతిథో అస్య దేవదేవస్య భగవతో నారాజనస్య శ్రియఃపతేః పురుషోత్తమస్య శ్రీమతు అఖిలాండ కోటి బ్రహ్మాండ నాయకస్య పర వ్యూహ విభవ అంతర్యామి అర్చ స్వరూపిణః శ్రీభూనీల సమేతస్య శ్రీ కళ్యాణ వెంకటేశ్వర స్వామినః ప్రీత్యర్థం త్రిదినాద్వర ప్రయుక్త వసంతోత్సవం కర్మ కరిష్యమానః. తృతీయ దినే మాధ్యాహ్నకాలే స్వామినః ప్రీత్యర్థం విశేష స్నపనం కర్మ కరిష్యమానః. అస్య యజమానస్య రేజర్లగోత్రోద్భవస్య వెంకటేశ్వర్లు నామధేశ ధర్మపత్ని సమేతస్య వరలక్ష్మీనామ్న్యాః ఈశ్వరనితిన్నామ అనుకోండి. సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ పురుషార్థ ఫల సిద్ధ్యర్థం స్వామినః తృప్త్యర్థం విశేషతః వసంతోత్సవం ఆచార్య ముఖేన అహం కారయిష్యే. సర్వం శ్రీ శ్రీనివాసార్పణమస్తు. వాద్యం
सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गलौ पुरुष एवेदगो सर्वम् यद्भूतं यच्च भव्यम् भूतामृतत्वस्येषानः अन्नेनातिरहति एतावानस्य महिमा ज्यायागच्छ पुरुषः पादोऽस्य विश्वभूतानि पादस्यामृतं दिवि त्रिपादोऽध्व उदयेत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् आसनानसने अभि तस्माद्विराडजायत राज अधिपुरुषः स जातो अत्यरिच्यत चात्मविबध पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वत सन्तो अस्यासीदाज्यम् ग्रीष्म शरद्धविः सप्तास्यासन् परिधयः सप्त समिधः कृताः देवाय यज्ञन्तन्वानाः भद्रन् पुरुषं पशु तयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त रचयश्च ये तस्माद्यज्ञात् सर्वहुतः संभृतं पृषदाज्यम् पशुगस्तागश्चक्रे वायव्यान् रण्यान् राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः च सामान्य जग्निरे छन्दागोऽसि जज्ञिरे तस्माद् यजस्तस्मादजायत तस्मादस्व अजायन्त ये के च भयादतः गावो हजज्ञिरे तस्माद् तस्माज्जात अजावयः यत्पुरुषं व्यदधुः विधा व्यकल्पयन् मुखं किमस्य कौ बाहो भूरुपादावुच्येते ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः पुरोददस्य यद्वैश्यः अभ्यागं शूद्र अजायत चन्द्रमा मनसो जातः सूर्य अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णाद्यो समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् कालोकागो
कल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वाभिवदनुजदास्ते धाता पुरस्ताद्यमुदा जहार प्रविद्वान् प्रदिशश्चतस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अजनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमा यासन् देहनागं महिमानः सजन्ते यत्र पूर्वे साध्या सन्ति देवाः अभ्यसम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति पुरुषस्य विश्वमजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ईश्च ते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाणाम् मनिषाणः सर्वं मनिषाणाम् सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वन्नारायणं देवमक्षरं परमं प्रभो विश्वतः परमं नित्यं विश्वन्नारायणगं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायण परं ब्रह्म दत्त
त्वन्नारायणः परः नारायण परो ज्योतिरात्मा नारायण परः किञ्चिज्जगज्जस्मिन् दृश्यते श्रूयते विभा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायण स्थितः अनन्तमव्ययं कविगं समुद्रेन्दं विश्वसम्भवं पद्मकोश प्रतीकाशकं हृदयं जाप्यधोमुखम् अधो निष्ट्यावितश्चान्तर्नाभ्यामुपरि तिष्ठति हृदयं तद्विजानीय विश्वस्यायतनं महत् सन्ततगं शिलाभिस्तुलं भच्याकोशसन्निभम् सत्यान्ते सुशिरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्च विश्वतामुखः अग्रभुग्विभजन् तिष्ठन्नाहारमजरः कविः सन्तापयते सन्देहमापाददलमस्तकम् तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्थ विद्युर्लेके वभास्वर नीवारशोकवत्तन्वीपीताभास्य तणोपमा शिखाया मध्ये परमात्मा व्यवस्थितः ब्रह्मा सशिवस्येन्द्रस्वोऽक्षरः परमस्वराट् हृदगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् त्वरेतं विरूपाक्षं विश्वरूपाय वै नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोर्नकं वीर्याणि प्रवचन्य पार्थिवानि विममे रजागंसिजो अस्कभाजदत्तरकं सदस्तं विचक्रमाणस्ते धरुखायो विष्णु रराठमसि विष्णु पृष्ठमसि विष्णु सप्ते स्थ विष्णु षोडशि विष्णु ध्रुवमसि वैष्णवमसि विष्णवे त्वादस्य प्रियमभिपाधो अस्य नरो यत्र देवजभमदन्ति क्रमस्य स हि बन्धुरित्था विष्णो पदे परमे मध्ववुत्साह तद्विष्णुस्तवते वीर्याय मृगोण भीमः कुचरो गिरिष्ठाः यस्योर्षु विक्रमणेषु अधीक्ष्यन्ते भुवनानि विश्वा परोमात्रया तनुवावृधाना महे त्ववन्भस्नवन्ति उभेते
विद्मरजसि पृथिव्या विष्णो देवत्वम् परमस्य वित्से चक्रमे पृथिवीमेष एताम् चेत्राज विष्णुर्मनुषेदसस्यन् ध्रुवासो अस्य कीलयोजनासः पुरेक्षितकं सुजनिमा चकार देवः पृथिवीमेष एताम् चक्रमे सदच्छ सम्महित्वा विष्णुरस्तु तव सस्तवीयान् एष गह्यस्य स्तविरस्य नाम अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधानि दधे पदम् समूढमस्य भागं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पसे इन्द्रस्य युज्यः सखा तद्विष्णोः परमं पदगो सदा पश्यन्ति सोदयः दिवेव चक्षुराददम् तद्विप्रासो विपन्यवो जागृवागो सस्समिन्धते विष्णोर्यः परमं पदम् हिरण्यवर्णाम् हरिणीम् वर्णरजतस्रजा चन्द्रां हिरण्यं हिरण्मये लक्ष्मी जातवेदो ममावः आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मये लक्ष्मी जातवेदो ममावः आवह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं प्रभोदं गावोधास्व विन्देयं पुरुषानहम् पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं महि सन्निधत्स्व श्रियै जातश्रिय आनिर्याय श्रियं वयो ऋतुभ्यो दधाति श्रियं वशाना अमृतत्वमायन् भवन्ति सद्य साविता विदद्रौ श्रिय एवैनं तच्छ्रियामा दधाति सन्दतवृतावषट्कृत्यं सन्धत्यै सन्धीयते प्रजया पशुभिः य एवं वेद महादेव्यै च विद्महे विष्णुपत्नी च धीमहि नो लक्ष्मी प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि नो लक्ष्मी प्रचोदयात् भूमिर्भूम्ना योर्वरिणान्तरिक्षं महित्वा उपस्थिते देव्यदिते किमन्नादमन्नाद्यायादधे आयङ्गो पृष्टिरक्रमीधसदन्मातरं
प्रयन्सुवः रामविराजति वाक्पतङ्गाय शिश्रय प्रत्यस्य वहद्युभिः अस्य प्राणादपानच्चन्तश्चरति रोचना यक्षन्महिषस्वः क्रुद्धः परो वपमञ्जनो यदवद्या कल्पमग्ने तत्तव पुनस्त्वोद्दीपयामसि मन्यपरा तस्य पृथिवीमरदध्वसे आदित्या विश्वे तद्देवा वसवश्च समाभरन् मेदिनी देवी वसुन्धरा स्यात् वसुधा देवी वासवी ब्रह्मवर्चस पितॄणाम् श्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसोदरी सदने सत्यायने सीदा समुद्रपति सावित्री हनो देवी मह्यङ्गी महीधरणी महोव्यधिष्ठाः शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी सुरसरिदिह आयुमती जलसयनी श्रियन्धाराजा सच्चन्द परिमेदिनी सोपरिहत्तङ्गाय विष्णुपत्नी महीं देवी माधवी माधवप्रिया लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभा धराये विद्महे सर्वसिद्धि च धीमहि तन्नो धरः प्रचोदयात् धराये विद्महे सर्वसिद्धि च धीमहि तन्नो धरः प्रचोदयात् शृण्वन्ति श्रोणामृतस्य गोपा पुण्यमस्य उपशृणामि वाचम् महीं देवीं विष्णुपत्नीमयोर्या प्रतीचीमेन हविषाय जामः विष्णुर्गाय विचक्रमे महीं दिवं पृथिवीमन्तरिक्षम् तत्सोनैते श्रव इच्छमाना पुण्यग्श्लोकं यजमानाय गृह्णवती कृतवती सवितराधिपत्यैः पयस्वतीरन्तिराशानो अस्तु ध्रुवादिशां विष्णुपत्यघोराश्चेषानासः सोऽयमनोता बृहस्पतिर्मातरिष्वतवायुः सन्धुवानावता अभिनो गृह्णन्तु स्तम्भो दिवो धरुण पृथिव्या अस्येषाना जगत विष्णुपत्नी शन्नो मित्रस्यं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि कृतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु भक्तारभवतु अवतु भवतु भक्तारम् ॐ शान्ति
शान्तिः शन्नो मित्रश्यं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मवादिशम् प्रथमवादिशम् सत्यमवादिशम् तन्मवावीत् तद्वक्तारमवीत् आवीत् वक्तारम् ॐ शान्तिः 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 सहना भवतु सहनो भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 तच्छञ्जोरावृणीमहे गातुं यज्ञाय यज्ञपतये स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे चतुष्पदे ॐ शान्तिः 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 नमो वाचेय चोदिताय चानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमर्षिभ्यो मन्त्रगभ्यो मन्त्रपदेभ्यो मामृषयो मन्त्रकृतो मन्त्रपतयः परदुर्मामृषि मन्त्रकृतो मन्त्रपदे परदां वैश्वदेवीं वाचमुद्यासगो शिवामदस्तान् दुष्टान् देवेभ्यः सर्वमेद्यो सर्व पृथिवी सर्व विश्वमिदं जगत् सर्वचन्द्रश्च सूर्यश्च सर्व ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्माहमिदमुपस्तरणमुपस्तरणमुपस्तरणं मे प्रजायै पशूनां भूयादुपस्तरणमहं प्रजायै पशूनां भूयासं प्राणपानो मृत्योन्मापातं प्राणपानो मामहजिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमति देवेभ्यो वाचमुद्यासगो शुश्रूषेण्या मनुष्येभ्यस्तं देवा अवन्तु शोभायै पितरो न मदन्तु ॐ शान्तिः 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 शन्नो वातः पवतां मातरिश्वासन्नस्तपतु सूर्यः निसम्भवन्तु नः सघोरात्रे प्रतिधीयता समुषानो व्युच्छतु समादित्य उदेतु नः शिवानस्सन्धमा भव सुमृळीका सरस्वती माते व्योमसन्दृशे
वीरायैवास्त्वशिवास्त्वमध्वास्त्वमन्दो भूयास्मास्त्वमन्दोभूयाज्योऽस्मान्द्वेष्टियञ्च वयं विष्मः प्रतिष्ठासि प्रतिष्ठावन्तो भूयास्मम प्रतिष्ठायाश्चिष्मश्च प्रतिष्ठः स भूयास्मात् वेष्टियञ्च वयं विष्मः वातवाहि भेषजां विवातवाहि यद्रवः परं हि विश्वभेषजो देवानां दूत ईयसे विमो वातो वात आसिन्धोरापरवतः दक्षं मे अन्य आवादो परान्यवादो यद्रपः यतो वातते गृहे मृतस्य निधिरोहितः ततो नो धेहि जीवसे ततो नो धेहि भेषजम् ततो नो मह आवहवत आवातु भेषजम् शम्भोन्मयो भूर्न हृदे प्रण आयुगुंसितारिषतु इन्द्रस्य गृहोऽसितं त्वा प्रबध्ये सघोषास्वः सह यन्मे अस्ति तेन प्रबध्ये भवः प्रबध्ये स्वः प्रबध्ये भोर्भवः स्वः प्रबध्ये वायं प्रबध्येनातां देवतां प्रबध्ये स्मरणमखनं प्रबध्ये प्रजापते ब्रह्मकोशं ब्रह्म प्रबध्य ॐ प्रबध्ये अन्तरिक्षम् उर्वन्तरं बृहदज्ञयः पर्वताश्च यय वातस्वस्त्या स्वस्तिमान्तया स्वस्त्या स्वस्ति मानसानि प्राणापानो मृत्योर्मापादं प्राणापानौ मामहसिष्ठं मयि मेधा मयि प्रजां यज्ञस्तेजो दधातु मयि मेधां मयि प्रजा मयीन्द्र इन्द्रियं दधातु मयि मेधां मयि प्रजा मयि सूर्यो ब्राजो दधातु युभिरक्तुभिः परिपादमस्मानरिष्टेभिरश्विना सौभगेभिः तन्नो मित्रो वरुणो मामहन्तामदिति सिन्धुः पृथिवी उदज्जो कयानश्चित्र आभुवदूति सदा वृथः सखा सजिष्ठया वृता कस्त्वा सत्यो मदानां मगुंहिष्ठो मत्सदन्धसः दारुजेवसु अभीषुणः सखीनामभिता चरुतॄणाम् श्रोतिभिः वयस्वपर्णा उपसेतुरिन्द्रं प्रियमेधाऋषयो नाधमानाः हि पूर्णश्चक्षर्ममुग्धस्म निधयेव बद्धान् शन्नो देवीरभीष्टय आपो भवन्तु पीतये संयोरभिस्रवन्तु नः ईशानावार्याणां क्षयन्तीश्चर्षणीनाम् अपोयाचामि भेषजम् सुमित्रान आप ओषधयः सन्तु दुर्मित्रा तस्मै भूयासु
देष्टियम् च वयन्धिष्मा पोहिष्टामयो भवस्तान ऊर्जे दधातन महेरणाय चक्षसे शिवतमोरसस्तस्य भाजयते हनः उसतीरिव मातरः अरङ्गमामवो यस्य क्षयाय जन्मधा भोजन यथा जनः पृथिवी शान्ता साग्निना शान्ता सामे शान्ता सुजगो समयतो अन्तरिक्षगो शान्तम् तद्वायुन शान्तम् तन्मे शान्तगो सुजगो समयतु शान्ता साधित्येन शान्ता सामे शान्ता सुजगो समयतो पृथिवी शान्तिरन्तरिक्षगो शान्तिर्द्यो शान्तिर्दिशः शान्तिरवान्तरदिशा शान्तिरग्निश्शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गोः शान्तिरजः शान्तिरश्वः शान्तिर्पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः शान्त्या सर्वशान्त्या मह्यन्तिपदे चतुष्पदे च शान्तिम् करोमि शान्तिर्मे अस्तु शान्तिः श्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यम् धर्मश्चैतानि मोत्तिष्ठन्तु श्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यम् धर्मश्चैतानि मामाहादिषु स्वायुषो दोषधीनागरसेन पर्जन्यस्य सुष्मिन्नोदस्थाममृतागुम् अनच्चक्षुर्देवहितम् पुरस्ताच्छुक्रमुच्चरतु पश्येम शरधश्च तञ्जीवेम शरधश्च तन्नन्दाम शरधश्च तम् मोदाम शरधश्च तम् भवाम शरधश्च तगौ शृणवाम शरधश्च तम् प्रभ्रवाम शरधश्च तमजीताश्चाम शरधश्च तम् जोक्षसूर्यन्दृशे बिभ्राजमानः शरीरस्य मध्यात् समावृषरोहिताक्षसूर्यो विपश्चिन्मनसा पुनातु ब्रह्मणश्चोपन्यसि ब्रह्मण आदिस्थ ब्रह्मण आवपमंसि धारितेयम् पृथिवी ब्रह्मण महे धारितमेन महदन्तरिक्षम् दिवम् दाधार पृथिवी यदहम् वेद तदहम् धारयामि मामद्वेदोऽधिविश्रसतु मेधामनीषे मा विशतागो समीची भूतस्य भव्यस्यावरुद्धि सर्वमायुरयानि सर्वमायुरयानि आभिर्यददानको नमाप्यायय हरिभो वर्धमान
स्मदन्नो महासीद शान्ति शान्ति शान्तिः
सहस्रवा ज्ञानन्दनाय सर्वं सर्वस्याप्ते सर्वस्य नित्यै सर्वमेव देवाते सर्वं जयति हरिः ओम्। विना व्यङ्कटेशं ननाथो ननाथः सदा व्यङ्कटेशं स्मरामि स्मरामि हरे व्यङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।